ण्डवा विस्फुरज्योतिस्फाटिकलिङ्गमोनिबृहत् पूर्णेन्दुवान्तामृतैः हस्तोकात् प्रदलोकमीशमणिहं रुद्राडुवाकाञ्जबन्ध्याजन्नीप्सिद्धये श्रीभ्रमराम्बा समेत मल्लिकार्जुनस्वादेवता परब्रह्मणे नमो नमः। प्रार्थितः पूर्वकनमस्कार समर्पयामि। सद्योजातं प्रपद्यामि इत्यावाहनं समर्पयामि। सद्योजाताय वै नमो नमः। आसनं समर्पयामि। भवे भवेनाति पादयोः पाद्यं समर्पयामि। अतिभवे भवस्वमाम् उपचारिकमङ्गलस्नानम्। ओम आपोहिष्ठामयो भवस्तानपूज्ये दधादनाय महेरणाय जक्षते यो पश्चिमतमोहस्तस्य धारयते हनः प्रसतीरवमात्रः तस्मान्नमावोजत्यक्षजा संवधा आपो जनयधा जनः इति शुद्धोदकस्नानं समर्पयामि। नमस्ते रुद्रमणियव उदोदशिरवे नमः। नमस्ते सुधन्वदेवाहुप्रिया भवते नमः। यातैरस्य पदवाजमन्नवोपवेदनोः यादवदयानोत्रमणया आदेर्द्रयवादनूनघोरापावगाहिणी अयानस्तनवाहंसवयागृहन्दाभिजाकशीः अहे गुच्छधर्वाञ्जं धर्वात्सयादधान्यः असंयस्ताम्रो अरुणबुधवभ्रुष्टुमङ्गलः हे देवान्मुद्राभितो दक्षिणस्तात्सहस्रशो वैदागुम्भेण इन्महे अभ्योपतत्पतिनीरग्रीवो विलोहितः उदयिरङ्गोपादृषण्णं उदयिनं विश्वाभूताधस्तोमदयादरः नमोऽस्तु नीरग्रीवासहस्राक्षाय विसुजे अथो ये अस्पृहत्वारोहन्तेभ्यो करं नमः। प्रपञ्चधन्वस्त्वभयोरात्नियोत्याम् यास्ते हस्त इषवत्पराता भगवो वपा अवदत्यधरस्त्वको सहस्राक्षसते शुधे निहीर्य हल्याणां मुखा शिवो नः सुमना भवान् विद्यन्धरः कपद्दिनो विशल्योपानभागुं उदा अनेहन्नस्येष आभुरस्य निषङ्गधिः याते हेतरमेढुष्टमहस्ते बभूवते धनुः हरिके नमो नमो बभ्रजाय पुष्टानां मदके नमो नमो भवस्य हेर्षीर्गतां मदके नमो नमो वज्राय तथाविने क्षेत्राणां मदके नमो नमः स्थूतायाहुजायवनानां पदके नमो नमो रोहिताय स्थपदये वृक्षाणां पदके नमो नमो मन्त्रिणे वाणिजाय कक्षाणां पदके नमो नमो भवन्तये वारिवस्कृताय औषधीनां पदके नमो नमः उच्चैर्घोषाय क्रन्दयते पत्नीनां वदये नमो नमः कृष्णवीराय धावते तत्पनां वदये नमः नमस्तहमानाय वदये नमो नमः भगवधाय निषङ्गिणेस्तेनां वदये नमो नमो निषङ्गिण गिरिचराय कुलुञ्चानां वदये नमो नमः इषमभ्यो धन्वाविभ्यश्च वो नमो नमः आदन्वानिकेभ्यः प्रतिदधानेभ्यश्च वो नमो नमः आयुद्धभ्यो विसर्जभ्यश्च वो नमोऽस्यभ्यो विद्यभ्यश्च वो नमो नमः आसीनेभ्यश्च यानेभ्यश्च वो नमो नमः स्वपभ्यो जाग्रभ्यश्च वो नमो नमस्तिष्ठभ्यो धावद्भ्यश्च वो नमो नमः सभाभ्यश्च वो नमो नमः उगणाभ्यश्च वो नमो नमः गुप्तेभ्यो गुप्तपरिभ्यश्च वो नमो नमो प्राणेभ्यो प्रातपदिभ्यश्च वो नमो नमो गणेभ्यो गणपतिभ्यश्च वो नमो नमो विरूपेभ्यो विश्वरूपेभ्यश्च वो नमो नमो महद्भ्यः पुल्लकेभ्यश्च वो नमो नमो रथिभ्यो रथेभ्यश्च वो नमो नमो रथेभ्यः रथपतिभ्यश्च वो नमो नमः सेनाभ्यश्च वो नमो नमः कर्मारेभ्यश्च वो नमो नमः पुञ्जिष्टेभ्यो निषादेभ्यश्च वो नमो नमः इषुभ्यो धन्वकभ्यश्च वो नमो नमो मृगयोभ्यश्वनिभ्यश्च वो नमो नमः स्वभ्यस्वपदिभ्यश्च वो नमः नमो भवाय रुद्राय नमः शनवाय भसवतये नमो नीतश्रीवाय चितिगन्धाय नमः भद्रे सव्युक्ततेजाय नमः सहस्राक्षाय शतधन्वने च नमो यजास्तामेधस्तमाय केशमते च नमो ह्रस्वाय नमो मनाय नमो बृहते च वसीम्याय नमो उर्वर्याय च
खल्याय नमस्लोक्याय जावधान्याय च नमो वन्याय कक्ष्याय नमः श्रवाय च प्रदश्रवाय नम आशुषेणाय च सुतभाय च नमः शूराय च अन्धते च हर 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 समस्याय नमः रुद्रस्तमानो अंजन्दे स्मन्नावन्तु सैता ये पृथिव्यान्तरिक्षे ये दिव्ये धामन्नम्बातो वारुषामिषवस्तेभ्यो दशप्रदेशेत्तरोदेशेत्तरोत्सवास्तेभ्यो नमस्ते नो मनयन्तु ते मुत्स्वास्तुतोत्सवेक्षे तं भोजं भेदभामि प्रियम्बरं गिरामहेयसन्धिं पुष्टिलक्षणो उर्वाणिगो भरणं मत्स्योर्मुखेयमामृतादो योर्प्रोत्नुयात्स्यामोषधेभ्योऽर्त्रा भुवनाद्वेषतस्मै रुद्राय नमोऽस्तु एते सहस्रमयुरम्बाषामृत्योऽमत्याय हन्तमे तान् यज्ञस्य मायया मानवजामहे मृत्यवे स्वाहा मृत्यवे स्वाहा प्राणकाणीरन्धरसुरुक्षोमविधानतजः तेनान्येनाप्याय नमोर्द्राय विष्णवे क्रीडाद मे मोदश्च मे जातञ्च मे यस्य मे सोऽस्मिञ्च मे सुकृञ्च मे अप्सिञ्च मे वेऽस्मिञ्च मे भोपञ्च मे भविष्यस्य मे स्वमधश्च वरस्मिञ्च वरदश्च मे लक्ष्मिञ्च मे फ्लुप्तश्च मे मातिश्च मे स्वभदश्च मे चञ्च मे मयश्च मे प्रजञ्च मे लोकामश्च मे कामश्च मे सोमनश्च मे भद्रञ्च मे श्रेयश्च मे वस्यश्च मे हश्च मे भगश्च मे द्रविणञ्च मे अन्दार मे हत्तार मे क्षेमच्च मे धृतिश्च मे विश्वञ्च हश्च मे ज्ञात्रिश्च मे सोऽश्च मे स्थोश्च मे हेयञ्च मे रजश्च मृतञ्च मे अमृतञ्च मे मेनामृश्च मे दीपाश्च मे दीर्घायुश्च मे सुगन्ध मे सोषाक मे सुवृत्त मे ऊर्च मे सुमृतार्थ मे भयश्च मे धच्च मे भगश्च मे वरज मे